ध्वरसो विवादसे यंसो गोपा रक्षसे ब्रह्मणस्पते तवन्नो गोपाः पथिकृद्वे जक्षणस्तवौ व्रताय मतिभिर्जरामहे बृहस्पते यो नो अभिवरो दधे स्वतमरं मर्दो दुच्छुनाहरस्पते उदवायो नो मर्जयादनागसोरातीवामर्दस्सानुको वृकाः बृहस्पते अपदं वर्धयापदः सुगन्नो अस्यै देववी तये कृधे तरातारन्त्वा तनूनां हवामहे वस्परतर्दिवक्तारमस्मयम् बृहस्पते देवनिदो निबर्हयमादु वा उत्तरं सुम्नमुन्नाशन्न त्वया वयं सुहृदा ब्रह्मणस्पते स्पारः वसो मनस्यादधीमहि यानो दूरे तळितो या अरातयो विसन्ति जम्बजाता नप्नसाः त्वया वयमुत्तमन्देमहे बृहस्पते यासस्नेनायुजा ॐ विष्णोरनुगां वीरयाणि प्रवोचय पारदेवानि विममेरडांसि यो अस्कवायरुत्तरं सदस्तं विडकर मानस्त्रे धोरुगायः प्रतद्विष्णुस्तव देवीर्येण मृगो न भीमकोचरोगी दृष्टाः यस्योरुषत्रिषु विक्रमणेष्वदीक्षियन्ति भुवनानि विश्वा ॐ यस्ते मन्यो विदधवज्रसायकसः ओजः पुष्यते विश्वमानुषग साह्यामदा समार्यन्तवयायुजा सहस्कृते न सहसा सहस्रपदा मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विषईर्ते मानुषेर्याः पाहिनो मन्यो तपसा सजोषाः अभिमन्यो तपसस्तवीयान् तपसा युजा विजहि शत्रून् अमितरः वृतरः दस्युः च विश्वावसून्याभरात्तवन्नाः त्वं हिमन्यो अभिभूत्योडास्वयंभूर्भामो अभिमातिशाः विश्वजर्षणिः सहोरिस्सह वा न समास्वोजः पुरतनासुधेः अभागस्सन्नपपरेतो अस्मितवक्रत्वा तविषस्य परचेतः तन्त्वा मन्यो अकरतुर्जीळाहंस्व तनूर्बलदेयाय मेहि अयन्ते अस्म्युपमेह्यर्वाङ्प्रतीचेन सहुरे विश्वधायः मन्यो वज्रन्नभिमामववृत्स्वहना वदस्यों वरुतवोऽध्यापेः अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घना बभूरि जुहोमीते धरुणं मध्वो अग्रमुभा उपांश प्रथमापि बाबा त्वं हिमन्त्वया मन्यो सरथमारुडन्तो हर्षमाणासो दृशिता मरुत्वः तिग्मेशव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरीव मन्योत्विषिदः सहस्वसेनानीर्नः सहुरे भूतयेधि
हतवाय शत्रून् विभडस्व वेद ओजो विमानो विमृधो नुधस्वा सहस्वमन्यो अभिमातिमस्मे रुजन् मृणन् प्रमृणन् प्रेहि शत्रून् बृहस्पदे प्रथमं वाचो अग्रं यत्परैरतनामधेयन् दधानाः यदेषां श्रेष्ठं यद हरिपरमासीत् प्रेरणा तदेशान्निहितं गुहाभिः उत्सूर्यो बृहदर्जीं शशरेत् पुरविश्वा जनीममानुषाणां समोदिवाददृशे रोचमानः करात्तवा कृतः सुकुरुद कर्तृभिर्भूद उदुत्यञ्जातवेदसन्देवं वहन्ति केतवाः दृशे विश्वाय सूर्यम् अपत्येतायवो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वरक्षसे अदृशरमस्य केतवो विरशमयो जनाम् अनु भ्राजन्तो अग्नयो यथा तरणिर्विश्वदर्शदो ज्योतिष्कृदसि सूर्या विश्वमाभासि रोचनम् प्रत्यं देवानां विषः प्रत्यङ्गुदे शिमानुषान् प्रत्यङ्ग विश्वं स्वरदृशे येनापावकजक्षसाबुरण्यन्तञ्जनाम् अनु त्वं वरुण पश्यसि विद्यामे शिरडस्पृथ्वः मिमानो अक्तुभिः पश्यञ्जन्मानि सूर्या सप्तत्वा हरितोरथे वहन्ति देवसूर्या शोचिष्केशं विचक्षणा अयुक्तसप्तशुन्धुवशोरो रथस्य नाप्त्याः ताभिर्याति स्वयुक्तिभिः उद्वयन्तमसस्परिज्योतिष्पश्यन्त उत्तरम् देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उद्यन्नद्य मित्रमः आरोहन्नुत्तरान् दिवम् रुद्रोगं मम सूर्यहरिमाणन् सनाशया शुकेषु मे हरिमाणन्निदध्मसि उदगादयमादित्यो विश्वे न सहसा सः द्विषन्तं मह्यं रन्धयन्मो अहं द्विषते राधं चित्रं देवानामुदगादनीकं चक्षुरं मित्रस्य वरुणस्याग्नेः अपराद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्थुषश्च नमो महद्भ्यो नमो अर्भगेभ्यो नमो युवाभ्यो नमो आशिनेभ्यः यजामदेवान्यदिशकनवा ममाज्याय सस्यं रुक्षिरेवाः नमो स्वस्ति। ओम भद्रं कर्णे विष्णुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवांस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।
पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेद योपमायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो आयतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपापायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेद आयतनवान् भवति आपो अमुष्यतपद आयतनम् आयतनवान् भवति य एवं वेद योपमायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद योऽप्सुनाव प्रतिष्ठतां वेद प्रत्येव तिष्ठति ॐ राजाधिराजाय प्रसह्य साधिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय
यमह्यं का पुढचं म्हणा. इंद्रो दधीचो अस्तभिः माईकवर म्हणा, माईकवर म्हणा. इंद्रो दधीचो अस्तभिः रुद्राण्यप्रतिष्कृतः जघानवतीर्नवा इच्छन्नश्वस्य क्षीरः पर्वतेष्वपश्चिदम् तच्छ्रियन्वक्षणवते अत्राह गौर्मन्वत नाम त्वष्टुरपीच्छम् इत्था चन्द्रमसो गृहे इन्द्रमिग्गाथिनो बृहत इन्द्रमर्केभिरर्किणः इन्द्रं वाणेरनूषत इन्द्र इद्धर्यो स च सम्मिश्ल आवशो युजा इन्द्रो वज्रहिरण्यः इन्द्रो दीर्घाय चक्षसे आसूर्यगरोह्यो दिवे विगोभिरद्भिमैरयत इन्द्रं वाजेषु नो अवा सहस्रप्रधनेषु च उग्र उग्रविरुतिभिः तमिन्द्रं वाजयामसे महे वृत्राय हन्तवे स वृषा वृषभो भुवत इन्द्रः सदामने कृतः ओजिष्ठः सबले हितः द्युम्नी श्लोके स सौम्यः गिरा वज्रो न संवृतः सबलो अनपच्युतः ववक्षुरुग्रो अश्रुतः चक्षुषो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते यो माघायुरभिदासते तमग्ने मेन्यां मेनिं कृणु यो मा चक्षुषा यो मनसा यो वाचा ब्रह्मणा घायुरभिदासते तयाग्ने त्वं मेन्याम् अमुमेनिं कृणु यत्किञ्चासौ मनसा यच्च वाचा यज्ञैर्जुहोति यजुषा हविर्भिः तन्मृत्यो निरुतित्या संविधानः पुरादिष्टा सदव्रतः हन्तु यातु धाना निरुतिरादुरक्षः सा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेतकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेन तिरोहति एतावानस्य महिमा अथोज्जायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयेत् पुरुषः पादोऽस्येहा भभात् पुनः ततो विश्वं व्यक्रामत् शासनान् शने अभि तस्माद् विराड जायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासि राज्यम् ग्रीष्म इद्मः शरद्धविः तयज्ञं बर्हिषिं प्रौषन् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः संभृतं वृषधाज्यम् पशुगस्तागश्चक्रे वायव्यान आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः सृजः सामानि यज्ञिरे
छन्दागुमुदिरग्निरे तस्मात् छाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहु काऊरुपादः उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरो तदस्य यद्वैश्यः पद्भ्यां शूद्रो अजायता चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायता मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायता नाभ्या आसीदन्तरिक्षम् शेष्णोद्यौ समवर्तता पद्भ्यां भूमिर्षश्रोत्रात् तथा लोकाम् अकल्पयन् सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवाय यज्ञन्तन्वाना अपघ्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् हनाकं महिमानः सचन्ते यत्र पूर्वे साध्यान् सन्ति देवाः देवा अवन्तु नो यतो विष्णुर्विडकरमे पृथिव्या सप्तधामभिः इदं विष्णुर्विडकरमे त्रेधानि दहरे परम् समूलमस्य वां सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णो परमं पदं सदा पश्यन्ति सूर्यः दीवचक्षुराततं तद्विप्रासो विपन्यवो जागृवांसमिन्धते विष्णोर्यत्परमं पदम् ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनीषाणा अमुं मनीषाणा सर्वं मनीषाणा हरि ओम शतायुधाय शतवीर्याय शतोतये भीमातिशाय शतयो न शरदो अजितानिन्द्रो नेषदति दुरितानि विश्वा ये चत्वारः पथयो देवयानन्तरा पृथिवी यदि तेषां तस्मै देवाः परिरक्षते ग्रीष्मो हेमन्तौ तनो वसन्तः शरद्वर्षा सुवितन्नो अस्तु तेषां ऋतूनागशतशारदानां निवातये श्यामवये श्यामः इदवत्सराय परिवत्सराय संवत्सराय कृणुतां बृहन्नमः तेषां
समनैष्टदेवा त्वया वसेन समशीमयित्वा स नो मयो भूपितो आविशस्वशनो गायतनुवे ॐ ओषधयः संवदन्ते वदन्ते सोमेन सह राज्ञा राज्ञेति राज्ञा यस्मै कृणोति ब्राह्मणः तं राजन् पारयामसीति पारयामसि श्रीर्वरचस्वमायुष्यमारोग्यमाक्षोभमानम् मह्यते धान्यं धनं पशुं बहुपुत्रलाभं संवत्सरं दीर्घमायुः आयुर्विश्वं विश्वमायुर श्रीमहि प्रजान्त्वष्ट रादि निधे यस्मे शतञ्जीवेम शरदो स्वस्ति। ओम दक्षयोरावृणीमहे घातयज्ञाय घातयज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै नमो ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै ओषधीभ्यः